दाक्षिण्यं स्वजने दया परिजने शाठ्यं सदा दुर्जने प्रीतिः साधुजने नयो नृपजने विद्वज्जने चार्जवम्। शौर्यं शत्रुजने क्षमा गुरुजने कान्ताजने धृष्टता। ये चैवं पुरुषाः कलासु कुशलास्तेष्वेव लोकस्थितिः। अयि लोकस्थितिसन्धारकाः गुणिनः सुधियः च दर्शकाः वार्तावल्याः एतस्मिन् विविधभाषा विचाराधृते अभिनवे अंके भवतां समक्षं समुपस्थितः अहमेष नारायणदत्तमिश्रः सश्रद्धं विनम्रम् अभिवादनं प्रस्तौमि। एतस्मिन् स्वागतावसरे अहं गवीशद्विवेदी अपि भाषाप्रेमिणः दर्शकान् वन्दे। अथ सहर्षं विज्ञापयितुकामः यदस्माकं जीवने भाषाणां भवति अत्यन्तं माहात्म्यम् इति। नूनं माध्यमभूताः एताः भाषाः तु जीवनस्य गुह्यं सर्वमपि यथा यथं यथा कालं च अस्माकं समक्षम् उपस्थाप्य शिक्षयन्ति प्रेरयन्ति च। प्रेरणाप्रदायकानि सुभाषितानि अपि एतासु भाषासु अन्वितानि भवन्ति, विशिष्य संस्कृतभाषायां। सत्यमेव। एतादृशेषु एव नीत्यादिप्रेरणापरकेषु सुभाषितेषु अन्यतमं प्रयत्नपथप्रबोधकं हि एतदङ्कीयं सुभाषितं सर्वादौ इह सम्प्रस्तुमः। अरणिमन्थने जाते युविरन्तुं न चेष्टते स एव लभते वहनिमेवं सिद्धेरपि प्रथा। अरणि मंथन यानी घर्षण से आग निकालने की प्रक्रिया में जो रुकने का प्रयास नहीं करता है वह ही अग्नि को उत्पन्न करने में समर्थ होता है। सफलता प्राप्त करने की भी यही स्थिति होती है जो लगातार लगे रहने से प्राप्त होती है, रुकने से नहीं। In the process of extracting fire through friction, only that person is capable of producing fire who does not try to stop. The same is the case with achieving success, which is achieved by being persistent and not by stopping. सफलतावाप्तये सततं प्रयत्नरतैः भवितव्यम् अस्माभिः सर्वैः अपि। अथ क्रिया केवलम् उत्तरम् इति तु जानीमः एव वयम्। अथ च जानीमः जगति घटितान् विविधान् घटनाक्रमान् अपि। परं जगति जातासु काश्चन चेताः प्रमुखाः वार्ताः एव वयम् उपस्थापयामः प्रवाहमयस्वरेण एतस्मिन् प्रवाहि वार्ता प्रभागे। प्रधानमंत्री नरेंद्र मोदी नवदिल्ली स्थिते भारतमण्डपम् इत्यत्र ITU-WTSA इत्यस्य विश्वदूरसञ्चारमानकीकरणसभायाः उद्घाटनं कृतवान्। सभायां 6G, AI, साइबर सुरक्षा इत्यादिषु महत्त्वपूर्णेषु विषयेषु विचाराः जाताः। प्रथमवारं तावत् एशिया प्रशान्तक्षेत्रे एतत् सम्मेलनं जातम् इति विशेषः। प्रधानमंत्री नरेंद्र मोदी अन्ताराष्ट्रियाभिधम्म दिवस समारोहे सम्मिलितः अभवत्। सभा सम्बोधनक्रमे असौ पालीभाषायाः अथ बौद्धमतस्य च माहात्म्यं सविशदं वर्णितवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अफ्रीका महाद्वीपीय देशानां यात्रावसरे अल्जीरिया, मॉरिटानिया, मलावी देशानां 7 दिवसीय राजकीय यात्रायामासीत्। अल्जीरिया, मलावी इत्यादि देशेषु असौ भारतीय समुदायमपि सम्बोधितवती। हरियाणा राज्ये पुनरपि संघटितं जातं भाजपा इत्येतत् दलीयं प्रशासनं। पंचकुलानगरे मुख्यमन्त्रित्वेन द्वितीयवारं शपथं गृहीतवान् नायब सिंह सैनिः। मुख्यमन्त्रिणं समेत्य 14 नेतारः कृतवन्तः मन्त्रित्वेन शपथग्रहणम्। उमर अब्दुल्ला इत्यसौ उपराज्यपालस्य मनोज सिन्हा इत्येतस्य उपस्थित्यां जम्मूकश्मीरक्षेत्रस्य मुख्यमन्त्रिपदस्य शपथं स्वीकृतवान्। सुरेन्द्रकुमार चौधरी इत्यसौ तत्र उपमुख्यमन्त्रिपदस्य शपथं गृहीतवान्। निर्वाचनायोगेन महाराष्ट्रराज्ये एकचरणवर्ति मतदानाय नवम्बर मासस्य 20तमः दिनाङ्कः उद्घोषितः। अपरत्र झारखण्डराज्ये चरणद्वये मतदानम् उद्घोषितम्। राज्यद्वये परं नवम्बर मासिके एव 23 दिनाङ्के जायेत मतगणना। शारदा इत्याख्यायाः संस्कृतपत्रिकायाः संस्थापकसम्पादकः सुख्यातः संस्कृतविद्वान् वसन्तानन्तगाड्गिलः हृदयगत्यावरोधात् प्राणान् अत्यजत्। असौ 94 वर्षदेशीयः आसीत्। तेन संस्कृतसमाराधकेन आजीवनं संस्कृतस्य पत्रकारिताक्षेत्रे सुबहु योगदानम् अनुष्ठितम्।
बेङ्गलूरुनगरे भारत-न्यूजीलैण्ड् दलयोः मध्ये क्रीड्यमानायां क्रिकेट् क्रीडायाः प्रथमनिकषस्पर्धायां प्रथमपाल्यां सत्यामपि दुःस्थित्यां भारतेन द्वितीयपाल्यां भद्रतरप्रदर्शनं कृतमस्ति। अयि प्रिय प्रेक्षकाः, प्रवाहिवार्ताः संवीक्ष्य समयः अस्ति आसन्नः केन्द्रज प्रभागपरायाः वृत्तप्रस्तुतेः। वृत्तं च अस्ति एतस्मिन् अङ्के भारतीयभाषाधृतम् एव। जानीयुः एव भवन्तः यत् भारतप्रशासनेन इतोपि 5 भाषाः शास्त्रीयभाषासूच्याम् अङ्गीकृताः सन्ति। काः सन्ति एताः अभिनवतया स्वीकृताः शास्त्रीयभाषाः? किं च अस्ति एतासां वैशिष्ट्यम् इति जानन्तु एतेन वृत्तविशेषेण। सृष्ट्याः आदिकालतः एव भाषाः कस्याः अपि संस्कृतेः रिक्थभूताः प्राणभूताः वा भवन्ति। व्यवहारसाधिकाः एताः भाषाः न केवलं व्यवहारम् एव साधयन्ति, अपितु मानवीयसभ्यतायाः ऐतिह्यं किञ्च सांस्कृतिकं माहात्म्यम् अपि वर्णयन्ति। भारतदेशः एतस्मिन् प्रसङ्गे विशेषरूपेण धन्यताम् आतनोति, यतः अत्र सन्ति विविधाः भाषाः, सकलकलाः च। अनतिचिरम् एव च केन्द्रीयमन्त्रिमण्डलेन शास्त्रीयभाषासूच्याम् इतोपि 5 भाषाः अङ्गीकृत्य भारतीयवाङ्मयस्य किं वा भारतीयभाषापरम्परायाः गौरवम् अभिवर्धितम्। शास्त्रीयभाषासूच्यां तावत् इतः पूर्वं संस्कृत, तमिल, तेलुगु, कन्नड, मलयालम, ओडिया इत्येताः 6 भाषाः आसन्। परम् अधुना मराठी, पाली, प्राकृता, समिया, बाङ्ग्ला भाषाः समेत्य आहत्य 11 भाषाः अत्र राराज्यन्ते। यथा संस्कृतस्य प्रचाराय प्रसाराय च भारतसर्वकारेण विशेषप्रयत्नाः विधीयन्ते, तथैव एतासां भाषाणामपि संरक्षणाय, विकासाय, वर्धापनाय च विशेषः प्रयत्नो विधास्यते इति मे विश्वासः। एताः सर्वाः अपि भाषाः प्रायशः सार्धसहस्रवर्षात् प्रागेव आविष्कृताः सन्ति। प्रचुरं साहित्यं विद्यते एतासु भाषासु। तत्सर्वमपि इदानीं प्रचारमेष्यति। भारतस्य प्राचीनं यद् गौरवं तद् गौरवमपि सर्वेभ्यः विज्ञापितं भविष्यति। वस्तुतः काचित् भाषा यदा प्रभृति शास्त्रीयभाषात्वेन परिगणिता भवति, तदा प्रभृति तस्याः पुनरुज्जीवनं समारभते। उदाहरणाय अनतिचिरम् एव अभिधम्म पर्व आयोजितं गतम्। तत्र च भारतस्य यशस्वी प्रधानमन्त्री नरेन्द्र मोदी पाली भाषायाः विषये भाषणं कृतवान्। सत्सु अपि शास्त्रीयभाषासु एतासां समक्षम् अवसराः समाह्वानानि च समानानि भवेयुः। तस्मात् एतासां संरक्षणं, संवर्धनम् अस्माकं सर्वेषाम् अपि दायित्वम् अस्ति। यतः भारतीयवैभवप्रदर्शनाय एताः शास्त्रीयभाषाः नूनमेव भारतीयज्ञानपरम्पराणां प्रस्तुतिक्रमे अग्रभूमिकां निभालयिष्यन्ति, अथ जगति भारतीयज्ञानस्य पुनः प्रतिष्ठां करिष्यन्ति इति अस्ति नः विश्वासः, शिवकामनाः च। गवीषद्विवेदि विहितं वार्तावलीवृत्तं डीडी न्यूज़। साधु नूनं भारतीयज्ञानपरम्परा सम्पोषिकाः एताः भाषाः भविष्ये भारताय भव्यतरतां भावयेयुः। अवश्यमेव। वस्तुतः भारतीयभाषाणां संवर्धनं प्रशासनेन अपि सततं क्रियमाणम् अस्ति। अत एव भारतप्रशासनस्य शिक्षामन्त्रालयेन अपि उच्चस्तरीया भारतीयभाषासमितिः संघटिता आसीत्। एतस्याः एव समित्याः अध्यक्षः बुद्धिमत् सुप्रबुद्धः अथ च भारतीयभाषाविद् अस्ति अस्माकं तृतीया प्रभागे अद्य संवादातिथिः। आयान्तु
दृश्यांकितं संवादम् एतम् अवलोकयामः। नमः समेभ्यः भाषाप्रेमिभ्यः विशेषतः संस्कृतानुरागिभ्यः। भाषास्थितिं देशे अथ शास्त्रीयभाषासु स्थितिं ज्ञातुम् अद्य वयं सम्पर्कसाधिताः स्मः चमुकृष्णशास्त्रीवर्येण सह। असौ तत्र भारतीयभाषासमितेः अध्यक्षत्वं निभालयति। महोदय वार्तावल्यां स्वागतम् अथ नमस्कारः। मम प्रथमः प्रश्नः यत् अनतिचिरमेव पञ्चभाषाः शास्त्रीयभाषात्वेन ख्यापितं गताः सन्ति। तावत् शास्त्रीयभाषास्वरूपस्य शास्त्रीया परिभाषा का इत्येव तावत् भवान् विज्ञापयतु। कामपि भाषां यदि शास्त्रीयभाषा इति उद्घोषयितुम् इच्छामः तर्हि तस्याः भाषायाः इतिहासः सार्धैकसहस्रवर्षतः 2000 भवेत्। तस्य पुरातनत्वं तावत् सुदीर्घं प्राचीनं स्यात् इति एकः विषयः। द्वितीयः विषयः तस्यां भाषायां मूलभूतं तद्भाषीयं साहित्यं भवेत्। अन्यभाषाभ्यः साहित्येभ्यः स्वीकृतं न, स्वीयं स्वतन्त्रं साहित्यं भवेत्, मौलिकं साहित्यं भवेत् इति द्वितीयः विषयः। तृतीयः विषयः सा भाषा तत्र विशिष्टा भवेत्। आधुनिकभाषातः सा भाषा अधिकविशिष्टा भवेत्, किञ्चित् विशिष्टा भवेत्। चतुर्थं इतिहासः यथा प्राचीनः तत्कालीनः ग्रन्थाः लिखितसाहित्यम् अपि भवेत् इति एवं चत्वारः अंशाः तत्र शास्त्रीयभाषात्वेन परिगणनाय मुख्यभूताः भवन्ति। वस्तुतः संस्कृतम् अपि शास्त्रीयभाषात्वं स्वस्यां समाविशति। अहं ज्ञातुकामः यत् काः अन्याः भाषाः याः साधारणजनाः न जानन्ति यत् वस्तुतः इमाः भाषाः अपि शास्त्रीयाः भाषाः इति। इदानीं यासां भाषाणां शास्त्रीयभाषा इति उद्घोषणा अभवत् ताः तु ज्ञायते एव। पाली, प्राकृत, बङ्ग्ला, असमिया अपि च मराठी इति पञ्चभाषाः। पुनश्च पूर्वं षड्भाषाः एवं प्राचीनभाषाः इति घोषिताः। तमिळ्, मलयाळं, कन्नड, तेलुगु, ओडिया, उत्कलभाषा एवं एताः पञ्चभाषाः। पुनः संस्कृतं षड्भाषाः एवं प्राचीनं पूर्वं घोषिताः षड्भाषाः इदानीं घोषिताः पञ्चभाषाः आहत्य 11 भाषाः अभवन्। इङ्ग्लिश् मध्ये क्लासिकल् लैंग्वेज इति कथ्यते खलु, एतस्य हिन्दीभाषायां संस्कृतभाषायां शास्त्रीयभाषा इति इदानीम् उच्यते। हिन्दीभाषायां मराठीभाषायाम् अभिजातभाषा इति कथ्यते क्लासिकल् लैंग्वेज इत्यस्य। तेलुगुभाषायां पुरातनभाषा इति कथ्यते। कन्नडभाषायां प्राचीनभाषा इति कथ्यते। एवं विविधभारतीयभाषासु एतासां नाम संस्कृतशब्दाः एव। एते सर्वे अपि शब्दाः संस्कृतशब्दाः पर्यायवाचिनः भवन्ति। शास्त्रीयभाषा, अभिजातभाषा, प्राचीनभाषा, पुरातनभाषा इत्यादि रूपेण। महोदय, शास्त्रीया भाषा वस्तुतः लोके तत्र प्रयुक्ताः न भवन्ति शास्त्रीयाः भाषाः इति तावत् साधारणम् अवगमनं भवति। यथा संस्कृतं यथा उच्यते यत् शास्त्रीया भाषा अपि लौकिकी भाषा अपि, तर्हि द्वयोः मध्ये तत्र कः भेदः? वस्तुतः सर्वाः आधुनिकभाषाः याः सन्ति ताः सर्वाः अपि भाषाः प्राचीनभाषायाः एव परम्परारूपेण अग्रे अनुवर्तमानाः भाषाः सन्ति। तेषामेव समये समये सर्वासु अपि भाषासु किञ्चित् नूतनाः शब्दाः युक्ताः भवन्ति। देशभेदात्, कालभेदात् उच्चारणे अपि भेदाः आयान्ति। विषयभेदात् शब्दावली नूतना प्रविष्टा भवति। एवं विषय आद्यता अपि परिवर्तनं भवति। यथा अद्यत्वे टेक्नालजी इति यत् कथ्यते ते विषयाः भाषासु अधिकतया प्रयुज्यन्ते। एवं प्रकारेण भाषासु कालान्तरेण गच्छता कालेन कतिचन परिवर्तनानि आयान्ति।
तस्य अर्थः एवं न यत् प्राचीनभाषा भिन्ना आधुनिकभाषा भिन्ना इति, परन्तु तत्र प्राचीनभाषा शास्त्रीयभाषाणां लक्षणे अपि तदपि उक्तमस्ति यत् भाषा अद्य व्यवहारे नास्ति चेदपि तस्य ग्रन्थराशिः साहित्यराशिः उपलभ्यते चेत् सा अपि शास्त्रीयभाषा इति रूपेण परिगणयितुं शक्यते इति। अहं ज्ञातुकामः यत् संस्कृतेन सह तत्र एतासां भाषाणां विशेषसम्बन्धः कीदृशः? सर्वासां भारतीयभाषाणां परस्परं सम्बन्धः अस्ति। तत्र सर्वासु अपि भारतीयभाषासु 50-60% शब्दानां प्रमाणं तु संस्कृतशब्दाः भवन्ति। अक्षरमालासु समानता अस्ति, ध्वनिव्यवस्थायां समानता अस्ति, वाक्यरचनायां समानता अस्ति, व्याकरणे अपि बहवः साम्यानि सन्ति, प्रत्ययाः बहवः समानाः भवन्ति। अतः एताः सर्वाः अपि भारतीयभाषाः एकपरिवारसदस्याः सन्ति। भारतीयभाषाणाम् एवं महान् सम्बन्धः अस्ति ध्वनिदृष्ट्या, वाक्यदृष्ट्या, व्याकरणदृष्ट्या, शब्दानां दृष्ट्या, पुनश्च साहित्यदृष्ट्या अपि। अद्यत्वे आधुनिककाले बहवः विषयाः विश्वतः सर्वतः स्वीकृताः, परन्तु प्राचीनकाले सर्वास्वपि भारतीयभाषासु यत् साहित्यं, विशेषतः शास्त्रीयभाषासु यत् साहित्यं निर्मितं, तस्य साहित्यस्य मूल विषयाणां मूलस्रोतः संस्कृतसाहित्यमेव। अपि च संस्कृतसाहित्येन अपि भाषाणां साहित्यं विषयवस्तु स्वीकृतं। पाली, प्राकृत, तमिळ् इत्यादि भाषाभ्यः विषयवस्तु संस्कृतेन अपि स्वीकृतं। संस्कृतसाहित्यतः विषयवस्तु इतरभाषाभिः अपि स्वीकृतम्। एवं भारते भाषाणां परस्परं सौहार्दम् आसीत्। महोदय, वस्तुतः साधारणीः भाषाः अपि इदानीन्तनाः ये जनाः सन्ति ते तथा न पठन्ति, नाम रुचिपूर्वकं न पठन्ति, केवलं विज्ञानं प्रविधिं नाम एवं विधानेव विषयान् ते पठन्ति। अहं ज्ञातुकामः यत् शास्त्रीयभाषाः पठित्वा ते किं कुर्युः, नाम अध्येतारः किं विधं क्षेत्रं प्रविशेयुः, तर्हि एवं विधस्य प्रश्नस्य किमुत्तरं भवत् तेषाम्? एवं सम्यक् एव उत्तमप्रश्नः पृष्टः। भारतीयतत्त्वानाम् आधारेण भारतस्य विकासः चिन्तनीयः इति। शिक्षानीतौ अपि रूटेड्नेस् इति विषये बहुधा उक्तमस्ति। रूटेड टू अवर कल्चर, रूटेड टू अवर ट्रेडिशन, नॉलेज ट्रेडिशन विशेषतया। तर्हि तदर्थं शास्त्रीयभाषाणां बहु महत्त्वं भवति। केवलं शिक्षाक्षेत्रे न, शास्त्रीयभाषासु विद्यमानज्ञानतः आर्थिकक्षेत्रे, प्रबन्धनक्षेत्रे, विज्ञानक्षेत्रे, राष्ट्रजीवनस्य सर्वेषु क्षेत्रेषु अपि अत्रत्य ज्ञानस्य उपयोगः भवति। सांस्कृतिकक्षेत्रे इत्यादि क्षेत्रेषु अपि सर्वत्र एतासाम् उपयोगः भवति। यः शास्त्रीयभाषाम् अधीतवान् सः एते शोधक्षेत्रे योगदानं कर्तुं शक्नोति, अनुवादक्षेत्रे योगदानं कर्तुं शक्नोति, लेखनक्षेत्रे कार्यं कर्तुं शक्नोति, विज्ञानक्षेत्रे कार्यं कर्तुं शक्नोति। ये सर्वत्र अपि एतेषाम् इदानीम् उदाहरणार्थं लॉ इति विधिक्षेत्रमस्ति। विधिक्षेत्रे एविडेन्स् एकः विषयः। एविडेन्स् विषये प्राचीनभारते किं किं चिन्तनमासीत्? यदि चिन्तनीयं शास्त्रीयभाषाणां ज्ञानम् आवश्यकम्। अतः कोर्ट् अधिवक्तॄणां लॉ क्षेत्र जड्जस् न्यायाधीशाः ये सन्ति तेषां सर्वेषां कृते अपि एतस्य आवश्यकता अस्ति। अतः एतत् शास्त्रीयभाषाः, शास्त्रीयभाषाज्ञानं च केवलं शिक्षाक्षेत्राय सीमितं न भविष्यति, सर्वक्षेत्रेषु सीमितं भवति। टूरिज़ं क्षेत्रे अपि एतस्य आवश्यकता भविष्यति। विदेशेभ्यः ये जनाः आगच्छन्ति, भारतं यदि सम्यक् अवगन्तुम् इच्छन्ति तर्हि प्राचीनभारतमपि तैः ज्ञातव्यम् अस्ति। भारतीयता अपि अवगन्तव्या अस्ति, भारतीयसंस्कृतिः अपि अवगन्तव्या अस्ति। तदर्थमपि अतः टूरिज़ं क्षेत्रे अपि ये कार्यं कुर्युः
तैः अपि एतत् शास्त्रीयज्ञानं प्राप्तव्यमस्ति। तत्र भारतस्य सम्यक् परिचयः कारणीयः चेत् शास्त्रीयभाषासु विद्यमानं ज्ञानं तैः अपि ज्ञातव्यम्। अतः एतेषां सम्बन्धः इतः परम् अग्रिमविकसितभारते गवर्नमेंट ऑफ इंडिया इत्यस्य यत् 93 डिपार्ट्मेंट्स् सन्ति, 65 मिनिस्ट्रीस् सन्ति, 65 मन्त्रालयाः सन्ति, तत्र सर्वत्र एतेषां प्रासंगिकता भविष्यति। अतः उद्योगावकाशः अपि भारतीयभाषाणाम् अपि च तत्रापि शास्त्रीयभाषा ज्ञानवताम् उद्योगावसराः अपि रोजगार अवसराः अपि अधिकाः भविष्यन्ति। सत्यं महोदय, अत्र भवता वार्तावल्यै समयः प्रदत्तः, तदर्थमहम् अत्र भवते धन्यवादान् विज्ञाप्य पुनः नौमि। नमस्कारः। गभीरः ज्ञानवर्धकः च संवृत्तः शास्त्रीयभाषाविषयकः शास्त्रीवर्येण सह साधितः एषः संवादः। एतत्तु दर्शकानां प्रतिक्रियाभिः एव ज्ञातुं शक्यं। वयं तु अधुना कार्यक्रमानुगुणम् अग्रे सरामः। अग्रिमे सोपाने अत्र अस्ति सिद्धा सुरसङ्गीतसमलङ्कृता विशिष्टा संस्कृतस्तोत्रप्रस्तुतिः। शृणुमः तावत्। कमलदलामल कोमलकान्ति कलाकलितामल भाललते सकलविलास कलानिलयक्रम केलिचलत्कलहंसकुले अलिकुलसङ्कुल कुवलयमण्डल मौलिनिलद्वकुलालिकुले जय जय हे महिषासुरमर्दिनी रम्यकपर्दिनी शैलसुते। करमुरलीरव वीजितकूजित लज्जितकोकिल मञ्जुमते मिलितपुलिन्द मनोहर गुञ्जित रञ्जित शैलनिकुञ्जगते निजगुणभूत महाशबरीगण सद्गुणसंभृत केलितले जय जय हे महिषासुरमर्दिनी रम्यकपर्दिनी शैलसुते। मनोमोदकरी प्रस्तुतिः, सुन्दरं गानं, चेतः प्रसादकं च चित्राङ्कनम्। ईदृशीः एव प्रस्तुतिः भवत्समक्षमानेतुं वयं स्मः सिद्धाः दर्शकाः। भवद्भिः अपि संस्कृतसङ्गीतानुरागिभिः प्रयतनीयमेतदर्थम् इति कार्यक्रमान्त्ये विज्ञापयन्तः पुनरपि अग्रिमे सप्ताहे आयास्यामः इत्यपि स्मारयन्तः च सम्प्रस्तुमः विनम्रं नमो वाकं वयं भवद्भ्यः। अयि मयि दीनदयाळुतया कृपयैव त्वया भवितव्यमु मे। अयि जगतो जननी कृपयासि यथासि तथानुमितासि रते। यदुचितमत्र भवत्युररि कुरुता दुरुतापम पाकुरुते। जय जय हे महिषासुरमर्दिनी रम्यकपर्दिनी शैलसुते। जय जय हे महिषासुर